हरि ओम। ओम श्री गुरुभ्यो नमः। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अष्टमं दशकं जगत्सृष्टिप्रकारवर्णनम्। एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानां सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्चरजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्रह्मकल्पजनुषां च परायुषान्तु सुप्तप्रबोधनसमास्ति तदा विसृष्टिः पञ्चाशदप्तमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्तते सौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् दिनावसानेत सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्जठरं समीयुः तदेदमेकार्णवमास विश्वम् तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्तसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशताखिलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिल जीवधाम्ना चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिप्रथमप्रबुद्धा प्रबोधयत्वां किल विश्वनाथ विभूत्य च त्वं जलकर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु तदाथ दृष्टिम् ततस्त्वदीयादयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यभस्मं निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानं तदेतदम्बोरुहकुट्मलन्ते कलेभरातो यपथे प्ररूढं बहिर्निरीतं परितस्फुरद्भिः स्वधामभेद्वान्तमलन्यकृन्तत् सम्फुल्लपत्रे नितरा विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रभुत्ताखिलवेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्पापितबद्मयोनिः अनन्तभूमा ममरोहराशिन्निरुन्धिवाता लयवास विष्णो नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ नवमं दशकं जगत्सृष्टिवर्णनम् स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशौ विवृताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजां महार्णवविगूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तव तनुन्तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहम् कुतस्विदिदमं पुजं समजनीति चिन्तामकात्
अमुष्य हि सरोरुह किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्रात्वनाम् स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिशन्न एकाग्रधीः समाधिफलमादते भवदनुग्रहैकाग्रही शतेन परिवत्सरे दृढसमाधिबन्धो लसत् प्रबोधविशदीकृतस्य खलु बत्मिनि सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्टपरितुष्टधीर्भुजगभोग भागाश्रयम् किरीटमुकुटोल्लसत्कटकका किरीटमुकुटोल्लसत्कटकहारकेयूरयुं मणिस्फुरितमेखलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभङ्गलतलोलसत्कौस्तुभम् वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शितप्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्या दृशोः कुरुष्व धियमाशु मे भुवन निर्मितौ कर्मठाम् इति द्रुहिणवर्णित स्वगुण बंहिमा पाहि माम् लभस्व भुवनत्रयी रचन दक्षतामक्षतां गृहाण मदनुग्रहं कुरु तपश्च भूयो विधे भवत्वखिल साधनी मयि च भक्तिरत्युत्कटेत्युदीर्य गिरमादधा मुदितचेतसौ वेधसम् शतं कृततपास्ततः स खलु दिव्य संवत्सरान् अवाप्य च तबो बलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजौ वायुना भवद्बलविजृम्भित पवनपाथसि पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजा निर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः नारायणाखिल गुरो भगवन् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ दशमं दशकं शिट्टि सॉरी वैकुण्ठवैदित्यवर्णनम् वैकुण्ठवर्तितपलोथ भवत्प्रसादात् अम्भोजयो निरसृजत् किल जीवदेहान् यो निरसृजत् किल जीवदेहान् स्थास्नूनि भूर्गमयाणि तथा तिरश्चाम् जाति मनुष्य निवहानभिदेव भेदान् मिथ्याग्रहास्मि मतिराग विकोप भीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दाम तामस पदार्थ विधान धूनः स्थेने त्वदीय चरण स्मरणौ विशुद्ध्यै तावत् सजर्ज मनसा सनकं सनन्दम् भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणीम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमत्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च हाविरिञ्चेद्यादौ रुरोद किल तेन स रुद्रनामा एकादशा एकादशाक्वयतया च विभिन्न रूपं रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तं रुद्राभिषिष्टभयदा कृतिरुद्रसङ्क
रुद्राभिषिक्त भयदाकृतिरुद्र शङ्खः सम्पूर्यमान भुवनत्रय भीतचेताः मा प्रजा सृज तपश्चर मङ्गलायेत्याचष्ट तं कमलभूर्भवति भवदीरितात्मा तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिरा क्रतुमुनिः पुलहः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रि दासः धर्मादिकानभिसृजन्नत गर्दमञ्च वाणी विधाय विधिरङ्ग च सङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजाननगना चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव बदाम्बुजमाश्रितोऽभूत् जानन्नुपायमतदेहमजो विभज्य भावमभजन्मनु तद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेश रोगान् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते। अथ एकादशं दशकम् सनकादीना वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैः श्रेयसः काननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वरा प्रापुरतीतकक्ष्याः भवदिक्तृक्षून् भवनौ विविक्षून् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशब्दौ भवदाश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयं स्थानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावत पार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यात कृपण्यगादीः त्वदीयभृत्यावथ काश्यपातौ सुरारिवीरा उदितौ द्वौ सन्ध्या समुत्पादन कष्टचेष्टौ यमौ च लोकस्य यमाविवाण्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं रुषाण्यरुन्धा निजवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियांक्ष्मां सलिले निमज्य चचार गर्वात् विनदन् गदावान् ततो जलेशा सदृशं भवन्तं निशम्य बभ्राम गवेषयं स्वां भक्तैकदृश्य सकृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते। अथ द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धवर्णनं च
स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् षष्ठारमाप शरणं भवदङ्घ्रिसेवा दुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्तीत् हा हा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलम् शरणय्यतोऽस्य नासापुटा समभव शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्भ तास्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरथा विधिरगात् सह सूनुभिः स्वैः कोसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदजितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जित घोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमना परिनद्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्मुख घोरघोणः तूर्णप्रदीनजलतः परिघूर्णदक्ष्णा स्तोत्रोन्मुनीन् शिशिरयन् नवतेरितत्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेन रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वं दृष्ट्वाथ दैत्यहतकेन रसातलान्ते सौवेशिताञ्जठितिकूटकिटिर्विभो त्वम् आपातु आपातुकान् विगणय्य सुरारिकेटान् दंशाङ्कुरेण वसुधाम तथा सलीलम् अभ्युद्धरन्नथ धरान् दशनाग्रलग्न मुस्ताङ्कुराङ्कित इवाधि कपीवरात्मा उद्धूत घोर सलिला जलधेरुतञ्चन् क्रीडा वराहवपुरीश्वरः पाहि रोगात् नारायण नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ त्रयोदशं दशकं हिरण्याक्षवधवर्णनम् हिरण्याक्षं तावद्वरद भवदन्वेषण परं चरन्तं सावर्ते भयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटपडुधीर्नारदमुनिः शनैरुचे नन्दन् तनुजमपि निन्दं स्तव बलम् समायावी विष्णोर्हरति भवदीया वसुमतीं प्रभो कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासा विदिश मुनिना दर्शितपथः भवन्तं सम्प्राप धरणिधर मुत्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तन् दितिसुतमवज्ञाय भगवन् महीन् दृष्ट्वा दंशाक्षिरसि चकितां स्वेन महसा भयोधावाधाय प्रसभमुदयुक्ता मृधविधौ
गदापाणौ दैत्ये त्वमपि हि गृहीतो न च गतः नियुद्धेन क्रीडन् घटघट रवोद्घुष्टवियता रणालोकौ सुख्यान् मिलति सुरसङ्घे धृतममुं निरुन्ध्या सन्ध्याथ प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिन् तव खलु गदोन्मर्दे तस्मिंस्तव खलु गदायाधिति भुवः गदाघादाद् भूमौ झटिति पतितायामहः भोः मृदु मृदुस्मेरास्यस्त्वन्तनुजकुल निर्मूलनचनं महाचक्रं स्मृत्वा करभुवि दधानो रुरुचिषे ततः शूलङ्कालप्रतिमऋषि दैत्ये विसृजति त्वयि चिन्तत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुतं स्वां समतनोत् गलन्माये मायास्त्वयि किल जगन् मोहनहरि न मोहनकरीः भवच्चक्रज्योतिष्कनलवनिपातेन विधुते ततो मायाचक्रे वितत घनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रकृतिभिरभिनन्तमसुरम् स्वपादाङ्कुष्ठेन स्वपादाङ्कुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपाथप्रमथितः गलद्रक्तो गलद्रक्तो वक्त्रा तपददृशिभिः श्लाघितगतिः ददात्वामुद्धामप्रमदभरविद्योतिहृदयाः स्तुतिभिरणुवन्नध्वरतनुम् त्वचिच्छन्तो रोमस्वपि गुषगणश्चक्षुषि घृतम् चतुर्होतारोङ्घ्रौ सृगपि वदने चोदरयिडा ग्रहा जिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वरदगलदेशेऽप्युस् विभो सोमो वीर्यं वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यातिस्तवनमुखरैर्मोदितमनाः मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते। अथ चतुर्दशं दशकं कपिलोपाख्यानम् समनुस्मृततावगाङ्घ्रियुग्मः समनुपङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितं ते कथयन् सुकन्निनाय समये खलु तत्र गर्दमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवं स्वामयुतं समाशिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोलसिताननविभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मणुपुत्रीन्दयिता न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः
समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात्गर्तममागति प्रतीक्षम् मनुनोपहृताञ्च देवहूतिं तरुणीरत्नमवाप्य गर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमतौ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहितकृद्वज्जननोत्सुको न्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निर निजभर्तृगिरा भवन्निषेवा निरतायामत देवदेवहूत्यां कपिलस्त्वमजायथा जनानां प्रतयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्तमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ पंचदशं दशकं कपिलोपदेशः मतिरिह गुणसक्ता बन्धकृतेष्वसक्ता त्वमृतकृदुपरुन्धे भक्तियोगस्तु शक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरुति त्वं देवहूत्यै न्यगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान् यपि हृदपि स साक्षी पूरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरुति त्वं देवहूत्यै न्यगादीः प्रकृतिगतगुणौघैर्नाज्यते पूरुषोऽयं यदि तु सजति तस्यां तद्गुणास्थं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरुति त्वं देवहूत्यै न्यगादीः विमलमतिरुपातैर्रासनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्गम् रुचितुलिततमालं शीलयेताणुवेलं कपिलतनुरुति त्वं देवहूत्यै न्यगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिदोघ प्रख्यचित्ताणुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरुति त्वं देवहूत्यै न्यगादीः अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनामय्य भक्तः कपिलतनुरुति त्वं देवहूत्यै न्यगादीः युवति जठर खिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोध पीडयोल्लङ्घ्य बाल्यं पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरुति त्वं देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाधोपगामी मयि निहितमकामं कर्म दूतपथार्थं कपिलतनुरुति त्वं देवहूत्यै न्यगादीः इति सुविदितवेद्यान् देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरतासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुदीच्यां
परम किमु बहुक्त्या त्वत्पदाम्भोज भक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपादस्वभक्तिं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते धन्यवाद बहिणी